ಆಮೇಲೆ ಹೇಳ್ತೀನಿ. ಓಕೆ, ಹರೇ ನಮಃ. ಇದಾನಿಂ ಕಿಮುಚ್ಯತೆ ತಪ್ತಮುದ್ರಾಧಾರಣಕಾಲಃ. ತಪ್ತಮುದ್ರಾಣಾಂ ಧಾರಣಂ ಕರಣೀಯಂ ಇತಿ ಶಾಸ್ತ್ರಸಂಗತಿರ್ವರ್ತತೆ. ಕಸ್ಮಿನ್ ಕಾಲೇ ತಪ್ತಮುದ್ರಾಣಾಂ ಧಾರಣಂ ಕರಣೀಯಂ ಇತಿ ವರ್ತತೆ. ಅತಃ ಉಚ್ಯತೆ ತಪ್ತಮುದ್ರಾಧಾರಣಸ್ಯ ಕಾಲಃ ಸಂಪ್ರತಿ ಕಥ್ಯತೆ. ತತ್ರ ವಸಿಷ್ಠಃ ಏವಂ ವದತಿ. ಚಕ್ರಸ್ಯ ಧಾರಣೆ ಕಾಲಂ ಬ್ರಾಹ್ಮಣಾನಾಂ ವಿದುರ್ಬುಧಾಃ ಜಾತಕರ್ಮಣಿ ವೈ ಕುರ್ಯಾತ್ ಚೌಲೋ ಉಪನಯನೇಪಿ ವಾ ಮಂತ್ರಗ್ರಹಣಕಾಲೇ ವಾ ಚಕ್ರಂ ಧಾರ್ಯಂ ವಿಧಾನತಃ ಇತಿ ಉಕ್ತಂ. एवञ्च तप्तचक्रस्य धारणं ब्राह्मणानां कदा भवेत् इति चेत् जातकर्मणि. यदा जातकर्माख्यं कर्म क्रियते षोडशसंस्कारेषु मध्ये जातकर्मसंस्कारः इति वर्तते. एवञ्च तदानीं तप्तमुद्रायाः तप्तमुद्रस्य मुद्राधारणस्य कालः भवति. तप्तमुद्रां स्वीकर्तुं शक्यते इति पण्डिताः वदन्ति. अथवा चौल उपनयनेपि वा. चौलं कर्म इत्यपि षोडशसंस्कारेषु अन्तर्भूतम् एकं कर्म. तस्मिन् काले मुद्राधारणं कर्तुं शक्यते, मुद्रास्वीकरणम्. अथवा उपनयनकालेपि तप्तमुद्रायाः धारणं भवेत् इति वसिष्ठस्य अभिप्रायः. अथवा एवमपि कर्तुं शक्यते. यदा अस्माभिः गुरोः सकाशं गत्वा तत्र तेन च यदा मन्त्राणां स्वीकरणं भवति तदानीं पुनः देहशुद्ध्यर्थं तप्तमुद्राधारणस्य कालः. तदानीं तप्तमुद्रायाः धारणं भवेत् इति उच्यते. एवञ्च तप्तमुद्राधारणस्य कालः इदानीम् उक्तः, परन्तु तप्तमुद्रायाः धारणं कुतः इति चेत् उत्तरत्र उच्यते. कुतः तप्तमुद्रायाः धारणे कारणं किम् इति सर्वम् उत्तरत्र उच्यते. वृद्धमनुरपि वृद्धमनुः एवं वदति. उद्वाहसमये स्त्रीणां पुंसां चैव उपनयने चक्रस्य धारणं प्रोक्तं मन्त्रे पञ्चायुधानि वा इति. स्त्रीणां विवाहसमये चक्रस्य धारणं भवेत्. यतः स्त्रीणाम् उपनयनकालः इति नास्ति, अतः चौलं कर्म इत्यपि नास्ति. अतः उपनयनकर्म न वर्तते. अतः विवाहसमये एव स्त्रीणां कृते तप्तमुद्रायाः धारणं भवेत् इति उच्यते. अथवा तत्रापि मन्त्रपूर्वकमेव चक्रस्य धारणं भवेत्. अथवा चक्रस्य धारणं प्रोक्तं मन्त्रैः पञ्चायुधानि वा इति वर्तते. प्रत्येकम् इदानीं चक्रस्य स्वीकरणकाले कश्चन मन्त्रः वर्तते. सुदर्शनमहाज्वाला कोटिसूर्यसमप्रभा अज्ञानानन्दस्य मे नित्यं विष्णोर्मार्गं प्रदर्शय इति वर्तते. पाञ्चजन्यध्वाना ध्वस्तपातकदञ्चय त्राहि मां पापिनं घोरसंसारार्णवपातिनाम् इति शङ्खमुद्रायाः कश्चन श्लोकः मन्त्रः वर्तते. एतादृशरूपेण तत्तत् शङ्खचक्रादीनां ये मन्त्राः सन्ति तेषां मन्त्राणां पठनपूर्वकं तत्र पञ्च आयुधानामपि धारणं कर्तुं शक्यते इति वृद्धमनुः वदति. ब्रह्माण्डभुवनारम्भ मूलस्थं भोगदादरः कौमोदकीकरे यस्य तं नमामि महेश्वरम् इति वर्तते. तद्वदेव संसारभयभीतानां योगिनाम् अभयप्रदः पद्महस्तेन यो देवो योगीशं तं नमाम्यहम्. अनन्तरं नारायणं नमस्तेस्तु नाममुद्राङ्कितं धरं दृष्ट्वैव लभते मुक्तिं चण्डालो ब्रह्मघातकः इति
पञ्चमुद्राणां धारणकाले पञ्चमन्त्राः सन्ति तेषां मन्त्राणां पठनपूर्वकं तत्र धारणं कर्तुं शक्यते इति एकः पक्षः। अपि च अन्येपि मन्त्राः भवन्ति तेषां विष्णुसम्बद्धानां तेषां मन्त्राणां पठनपूर्वकम् अस्माभिः शङ्खचक्रादीनां धारणं कर्तुं शक्यते। तत्र उच्यते तच्च चक्रादिकं प्रथमं सर्वकर्माङ्गत्वेन तप्तं धार्यम् इत्युक्तं पाद्मे इति उक्तम्। चक्रायुधं यद्वर्तते तत्र चक्रादिकं प्रथमं सर्वकर्म अङ्गत्वेन अस्माभिः यद्यत् कर्म क्रियते प्रशस्तम् अलौकिकम् अर्थात् वैदिकं यद्यत् कर्म क्रियते तत्तत् कर्मसु अस्माभिः चक्रस्य धारणम् अवश्यं करणीयम् इति उच्यते। तत्रापि प्रथमतः सर्वकर्माङ्गत्वेन चक्रादिकं तप्तं धार्यं तप्तं चक्रमुद्राधारणं शङ्खमुद्राधारणं करणीयम् इति उक्तम्। तत्र तदुक्तं पाद्मे प्रतप्तं बिभ्रूयाच्चक्रं शङ्खं च भुजमूलयोः श्रौतस्मार्तादिसिद्ध्यर्थं चक्रं धार्यं विधानतः अत्रैव उक्तम् इदानीम्। एवञ्च तप्तमुद्रायाः धारणे कारणं किम् इति प्रश्नस्य इदमुत्तरं भवति। प्रतप्तं बिभ्रूयाच्चक्रं शङ्खं च भुजमूलयोः अस्माकं द्वौ भुजौ वर्तेते भुजमूलयोः अस्माभिः तत्र दक्षिणभुजे पुनः प्रतप्तं चक्रं बिभ्रूयात् अनन्तरं वामभुजे पुनः तप्तं शङ्खं धारयेत् इति उक्तम्। एवञ्च भुजमूलयोः तत्र शङ्खचक्रादिधारणं करणीयम् इति उक्तम्। तत् कुतः किमर्थं धार्यते सर्वैः धारणं कुतः किमर्थं करणीयम् इति प्रश्नस्य पुनः उत्तरम् उच्यते श्रौतस्मार्तादि सिद्ध्यर्थम् अर्थात् श्रुत्युक्तं यत् कर्म वर्तते स्मृत्युक्तम् उपनयनादि यत् कर्म वर्तते यद्यत् वैदिकं कर्म वर्तते तस्मिन् कर्मणि यदा अस्माकं प्रवृत्तिर्भवति तत्र प्रथमतः देहशुद्धिरावश्यकी भवति। अतः देहशुद्ध्यर्थं तप्तस्य शङ्खस्य चक्रस्य च भुजमूलयोर्मध्ये धारणम् अवश्यम् अस्माभिः करणीयम्। अन्यथा किं भवति अस्माकम् अधिकारः न भवति। देहशुद्धिः सर्वत्रापि कर्माङ्गत्वेन देहशुद्धिरावश्यकी। उपनयनं कर्तुं प्रवृत्तो भवति कश्चन वटुर्वर्तते सः वटुः सर्वत्र भोजनादिकं कृतवान् अभक्ष्यं यद्वर्तते तदपि भक्षितवान् अगम्यस्थानं प्रत्यपि गतवान् एवम् अन्यैः म्लेच्छादिभिः साकम् अथवा व्यवहारः कृतो वर्तते। एवं रूपेण देहस्य कदाचित् अशुद्धिर्भवति। तादृश अशुद्धिनिवृत्त्यर्थम् उत्तरत्र अस्माभिः उपवीतं धार्यते उपनयनसंस्कारः भवति। संस्कारः कस्य भवति देहस्य संस्कारः भवति। अतः अशुद्धं देहमेव स्वीकृत्य संस्कारार्थं प्रवृत्तिं न कुर्यात्। अतः देहशुद्धिरावश्यकी इति दृष्ट्या तप्तशङ्खस्य तप्तचक्रस्य च भुजमूलयोः धारणं करणीयम्। तदपि गुरुरेव तप्तशङ्खं चक्रं च गुरुरेव ददाति। अतः गुरुद्वारा तप्तशङ्खचक्राणां धारणम् अत्यन्तम् आवश्यकम्। कुतः श्रौतस्मार्तादि कर्मणि अस्माकम् अधिकारसिद्ध्यर्थम् इति उच्यते। अतः भुजमूलयोः मध्ये
एवमुक्तम् एवञ्च सम्प्रदायप्राप्तं यत् कर्म वर्तते तादृशकर्मणि अस्माकम् अधिकारः भवति। एवञ्च शास्त्रमपि वर्तते सर्वत्र पुराणेषु तत्र तत्र वेदेषु च तप्तमुद्राणां धारणं करणीयम् इत्यत्र इति सर्वत्रापि अस्माकम् उपलभ्यते च। एवञ्च पुराणोक्तं श्रुत्युक्तं च इदं कर्म तप्तमुद्राधारणम् अपि च देहशुद्ध्यर्थं क्रियते इति दृष्ट्या तप्तमुद्राङ्कनं भवेत् इति उक्तम्। तत्र प्रमाणानि इदानीं बहूनि प्रमाणानि अस्माकम् उपलभ्यन्ते इत्युक्त्य श्रुति स्मृति इतिहास पुराण आगमाः तत्र तावत् श्रुतयः। यदि श्रुतिषु नोपलभ्यते तर्हि कुतः श्रुतौ नोक्तं केवलं स्मृतिग्रन्थेषु उक्तम् इति स्यात् तथा न भवेत् इति दृष्ट्या तत्र तावत् श्रुतयः एवं वदन्ति। रुचि अर्थात् रुचि इत्यस्य ऋग्वेदे इत्यर्थः। ऋग्वेदे तैत्तरीयके च एवं तैत्तरीय उपनिषदि च एवम् उक्तं। पवित्रं ते वितातं ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषु विश्वताः अतप्ततनूर्न तदामो अश्नुते श्रुतास यद्वहं तत्तत्समाशत इति इदं श्रुतिवाक्यं प्रमाणं कुत्र तप्तमुद्रा धारणविषये इदमेव वाक्यं प्रमाणम् अस्माकम् उपलभ्यते। अस्य अर्थः कः? इदानीं पवित्रं ते वितातं ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषु विश्वताः अतप्ततनूर्न दधामो अश्नुते श्रुतास इद्वहं तत्तस्तमारद इति। अस्य अर्थः कः? अस्य ब्रह्मणस्पते इति वर्तते। ब्रह्मणस्पते इत्यस्य अर्थः कः? ब्रह्मणः चतुर्मुखस्य ब्रह्मणः बृहजादिकी जीव कमलाधर शब्दराशिषु इत्य अभिधानात् इति उक्तम् अत्र। अस्य अर्थः कः? बृहत् ब्रह्म बृहदातुना निष्पन्नः अयं शब्दः ब्रह्म इति शब्दः। धातुः बृहदातुः बृहत् ब्रह्म इति वर्तते। एवञ्च बृहत्त्वं कुत्र वर्तते? चतुर्मुखब्रह्मणि वर्तते। अतः बृहत् ब्रह्म तदेव उक्तं। दात्वर्थाः के भवन्ति? दात्वर्थाः बृह जाति जीव कमलासन शब्दराशिषु इति वर्तते। बृहत् इत्यस्मिन् अर्थेपि ब्रह्म इति शब्दप्रयोगः वर्तते। ब्रह्म इत्यस्य ब्राह्मणजातिः इत्यर्थे प्रयोगः, ब्रह्म इत्यस्य जीवः इत्यपि अर्थो वर्तते। कमलासन शब्दराशिषु कमलासनः चतुर्मुखब्रह्मणि च ब्रह्म शब्दप्रयोगः वर्तते। शब्दराशिषु अर्थात् इदं भागवतं नाम पुराणं ब्रह्मसंहितम् इति वर्तते। ब्रह्मसंहितम् इत्यस्य ब्रह्म इत्यस्य अर्थः कः? वेदः इत्यर्थः। शब्दराशिषु इति उक्तं। शब्दराशिः नाम वेदः। एवञ्च वेदः इत्यस्मिन् अर्थेपि ब्रह्मशब्दप्रयोगः वर्तते। अतः बृहदातु निष्पन्नः अयं ब्रह्मशब्दः। तस्य अर्थाः के इति चेत् जातिः ब्राह्मणजातिः जीवः कमलासनः वेदः इति अर्थाः अस्माकम् उपलभ्यते। अतः ब्रह्मणस्पते इत्यत्र ब्रह्मणः पतिः ब्रह्मणस्पतिः तत्सम्बुद्धौ ब्रह्मणस्पते इति रूपम्। एवञ्च अत्र ब्रह्मशब्दस्य अर्थः कः? चतुर्मुखब्रह्म इत्यर्थः। एवञ्च चतुर्मुखस्य ब्रह्मणः पते पते इत्यस्य अर्थः कः? पतिः नाम कः? पालकः इत्यर्थः। पते हे पालका इत्यर्थः। चतुर्मुखस्यापि पालकः कः?
चतुर्मुखः अस्मान् सर्वान् पालयति, जगत् पालयति कः? चतुर्मुखः। चतुर्मुखस्यापि पालकः कः इति चेत् विष्णुः। अतः ब्रह्मणस्पते इत्यस्य अर्थः कः? हे विष्णो इत्यर्थः। ब्रह्मणस्पते प्रभुः, तत्र ब्रह्मणः प्रभुर्गात्राणि पर्येषु विश्वताः इति वर्तते। प्रभुः कस्य प्रभुः? त्वं प्रभुः, त्वं विश्वतः सर्वेषां प्रभुः इत्यर्थः। अस्य अर्थः कः इति अत्र लिखितम्। अतः विश्वतः सर्वस्य भवान् प्रभुः इत्यपि अर्थः भवति। तत्रापि विश्वतः त्वं प्रभुः, सर्वेषां विश्वतः गात्राणि पर्येषि। भवान् कुत्र अस्ति? विष्णुं प्रति इदानीम् उच्यते, चतुर्मुखब्रह्माणम् उद्दिश्य न। ब्रह्मणस्पते इत्यस्य हे विष्णो इत्यर्थः। त्वं कुत्र वर्तते भवान् इति चेत् जगति अणुरेणु तृणकाष्ठपरिपूर्ण गोविन्द, अणुषु तृणेषु काष्ठेषु सर्वत्रापि भगवान् विष्णुर्वर्तते। तदेव उक्तं विष्णुना। कुत्र उक्तं? गीतायां सुस्पष्टमुक्तवान् श्रीकृष्णः एव। मया तदमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वाणि भूतानि न चाहं तेष्वस्थितः। मया तदमिदं सर्वं, इदं सर्वं मया ततं व्याप्तं न दृश्यते किल। सर्वत्रापि भगवान् विष्णुर्वर्तते चेत् कुतो वा न दृश्यते इति चेत् मया ततमिदं सर्वं जगत् अव्यक्तमूर्तिना, अव्यक्तरूपेण अहमस्मि सर्वत्रापि। यदि व्यक्तरूपेण भवामि तर्हि भवतां प्रत्यक्षविषयो भवामि, परन्तु अव्यक्तरूपेण अहं सर्वत्र सर्वपदार्थेषु अन्तः बहिः सर्वत्रापि अहमस्मि। तदेव उक्तं श्रुतिषु, अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः। अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः इति। अतएव अस्माभिः गायत्री मन्त्रस्य जपकाले गायत्री मंत्रस्य प्रथमशब्दः अयमेव वर्तते। इदं वक्ति ओम भूर्भुवस्वः इति व्याहृतिः। अनन्तरं गायत्र्याः प्रारम्भः, अनन्तरं तत् सवितुर्वरेण्यं तत्। तत् इत्यस्य अर्थः कः? ततं। ततं नाम व्याप्तम् इत्यर्थः। सर्वत्र भगवान् व्याप्तः, सर्वत्रापि भगवान् वर्तते इति। सर्वशास्त्रेषु अपि एतदेव विष्णुमधिकृत्य उच्यते प्रथमतः। तदेव ईशावास्योपनिषदि उक्तम्। ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगत्। ईशावास्यमिदं सर्वम्, इदं सर्वम् ईशावास्यम्, ईशस्य आवासयोग्यं, सर्वत्रापि भगवान् वर्तते इत्येव तत्र उक्तम्। अतः सर्वत्रापि उपनिषत्सु, गीतायां वा अन्यत्र स्मृतिग्रन्थेषु वा भगवतः व्याप्तिरुच्यते। सर्वत्र भगवान् वर्तते। तदेव अत्रापि उक्तम्। इदानीं त्वं विश्वतः प्रभुः, सर्वतः अपि सर्वेषाम् अपि विश्वतः भवान् प्रभुः इत्यपि वक्तुं शक्यते। अथवा एवमपि अन्वयं कर्तुं शक्यते। प्रभुः त्वं सर्वेषां स्वामी भवान् इत्यर्थः। विश्वतः सर्वेषां, विश्वतः अर्थात् सर्वत्र गात्राणि पर्येषि व्याप्नोषि। गात्राणि इत्यस्य अर्थः कः? शरीराणि। पर्येषि, पर्येषि इत्यस्य पर्येषि व्याप्नोषि इति शब्दः वर्तते अत्र। पर्येषि व्याप्नोषि, पर्येषि व्याप्नोषि इत्यस्य अर्थः कः? व्याप्तः,
पर्येषि इत्यस्य सर्वत्र व्याप्तो वर्तते। जड़पदार्थेषु सर्वत्रापि वृक्षेषु सर्वत्रापि भगवान् व्याप्तः, अर्थात् जगति सर्वत्रापि व्याप्तो वर्तते भगवान् इति एकः अर्थः। पर्येषि इत्यस्य। व्याप्नोषि इत्यस्य अर्थः सर्वेषाम् अन्तर्यामितया स्थितः इत्यर्थः। सर्वजीवेष्वपि अन्तर्यामिरूपेण भगवान् वर्तते इति सूचयितुं सर्वत्र व्याप्तः इति उक्तं। जीवस्य अन्तः किं भगवान् वर्तते वा? हाँ वर्तते इति कथयितुमेव पर्येषि इति एक एव शब्दः न, व्याप्नोषि इति वर्तते। अतः पर्येषि पर्येषि इत्यस्य अतः पूर्णरूपेण उक्तं व्याप्नोषि इत्यर्थः। व्याप्तः न केवलं बहिरेव व्याप्तः सः, किन्तु जीवस्य अन्तर्यामिरूपेणापि भगवान् वर्तते। तत् कथं सिद्ध्यति इति चेत् उपनिषदि एतदेव उक्तं, यो विज्ञाने तिष्ठन् विज्ञानादन्तरः यं विज्ञानं न वेद यस्य विज्ञानं शरीरम् इति उक्तं। यो प्राणे तिष्ठन् प्राणादन्तरः यं प्राणो न वेद यस्य प्राणः शरीरम् इत्यादि रूपेण यो चक्षुषि तिष्ठन् चक्षुषोऽन्तरः एवं रूपेण सर्वम् उक्तं। तत्रापि एतदुक्तं, यो विज्ञाने तिष्ठन् विज्ञानादन्तरः। विज्ञानं नाम किं? जीव इत्यर्थः। एवञ्च जीवस्य अन्तः अदेव उक्तं पर्येषि इत्यस्य व्याप्नोषि इत्यर्थः। अतः प्रभुर्गात्राणि पर्येषु विश्वताः इति श्रुतिः। व्याप्नोषि सर्वत्र भवान् व्याप्तः, अर्थात् बहिरपि वर्तते अन्तः अपि वर्तते भगवान्। अनन्तरम् अन्तर्यामी रूपेणापि वर्तते इत्यर्थः। तादृश ते पवित्रं विश्वतः पर्येषि, विश्वतः गात्राणि प्रभुः भवान् पर्येषि सर्वत्रापि व्याप्तो वर्तते। तादृशः ते तव पवित्रं, पवित्रम् इत्यस्य अर्थः कः? चक्रम् इत्यर्थः। ते पवित्रं करे स्थितं यच्चक्रं वर्तते तच्चक्रं, तस्य नामधेयं किं? पवित्रम्। पवित्रम् इत्यस्य बहवः अर्थाः उपलभ्यन्ते। सुदर्शनचक्रम् इत्यस्मिन् अर्थे पवित्रशब्दः रूढः। यथा प्रोक्षणीशब्दः जले रूढः, तद्वदेव पवित्रशब्दः सुदर्शनचक्रे रूढः। अतः पविना त्रायते इति पवित्रम् इति अस्माभिः योगार्थः नैव प्रदर्शनीयः, यतः रूढिरेव वर्तते पवित्रशब्दस्य चक्रं सुदर्शनचक्रम् इत्यर्थः। अतः अत्र उच्यते, हे प्रभुः ब्रह्मणस्पते, हे विष्णो, प्रभुः सर्वसमर्थः सर्वस्वामी त्वं विश्वतः गात्राणि पर्येषि। सर्वस्मात् प्रदेशात् सर्वेष्वपि देशेषु गात्राणि सर्वाण्यपि शरीराणि भवान् व्याप्नोति इति पर्येषि। तादृशस्य तव हे विष्णो तव ते इति वर्तते, तव पवित्रं सुदर्शनचक्रम् इत्यर्थः। वेद निघण्टुः इति वर्तते, तत्र किमुक्तं? निघण्टु मध्ये एतत् सर्वम् उत्तरत्र उच्यते, अस्माभिः वक्तव्यम् इति नास्ति, अत्रैव लिखितं वर्तते। व्याप्नोषि अन्तर्यामिनो वर्तितः तादृशस्य ते तव पवित्रं नाम सुदर्शनं चक्रम्। अत्र पवित्रशब्दः सुदर्शने वर्तते, तदेव लिखितं। पवित्रशब्दः सुदर्शने रूढः, यथा प्रोक्षणीशब्दः जले रूढः
तद्वदेव पवित्रशब्दः सुदर्शने रूढः। रूढिश्च पवित्रशब्दस्य कुत्र वर्तते, कुत्र तथा उक्तं रूढिर्वर्तते इति कथं ज्ञायते? सुदर्शनचक्रे इति चेत् तदुक्तं सुदर्शने च दर्भे च पवित्रं क्षणसूत्रके इति वेदनिघण्टौ वर्तते। अपि च पुनः निघण्टौ सुदर्शनं सहस्रारं पवित्रं चरणं पविः इति निघण्टुमध्ये एतत् सर्वं लिखितम् इति ज्ञायते। एवञ्च वेदनिघण्टुः इति वर्तते। वेदनिघण्टुमध्ये पुनः पवित्रशब्दः सुदर्शनचक्रे, दर्भे, अपि च रज्जु क्षणसूत्रके इति वर्तते। क्षणसूत्रम् अस्माभिः कर्नाटकभाषायां सणबु इति उच्यते। तत्र क्षणसूत्रकेपि पवित्रशब्दं शब्दः रूढः। अपि च निघण्टुमध्येपि एतदुक्तं सुदर्शन सहस्रार पवित्र चरण पवि एते शब्दाः पर्यायवाचकाः इति निघण्टुमध्ये उक्तम्। अपि च श्रीशास्त्रम् इति वर्तते। श्रीशास्त्रे किमुक्तं? पवित्रं चरणं चक्रं लोकद्वारं सुदर्शनं पर्यायवाचकाह्येते चक्रस्य परमात्मनः इति उक्तं। परमात्मनः चक्रस्य एते शब्दाः पर्यायवाचकाः इति सुस्पष्टम् उक्तम्। के शब्दाः पर्यायशब्दाः के इति चेत् पवित्रं चरणं चक्रं लोकद्वारं सुदर्शनम् इति पञ्चशब्दाः पर्यायशब्दाः। कुत्र? परमात्मनः चक्रस्य विषये एते पर्यायवाचकाः भवन्ति इति लिखितम् इति श्रीशास्त्रे इति उक्तम्। अनन्तरं पुनः पवित्रं चरणं नेमिः हरिः चक्रं सुदर्शनं सहस्रारं प्राकृतघ्नं लोकद्वारं महोजसं नामानि विष्णुचक्रस्य पर्यायेण निबोध मे इति बहुलप्रयोगदर्शनात्। एतदपि उक्तं पवित्र इत्यस्य श्रीमन्नारायणस्य सुदर्शनचक्रम् इत्यर्थः। पवित्रं चरणं नेमिः हरिः चक्रं सुदर्शनः सहस्रारः प्राकृतघ्नः लोकद्वारम् इत्यादि प्राकृतघ्नं लोकद्वारं महोजसं एतानि नामानि तत् सहस्रारम् इत्येव, हारः इति न, सुदर्शनं सहस्रारं प्राकृतघ्नं लोकद्वारं महोजसं एतानि कस्य नामानि? विष्णुचक्रस्य पर्यायेण नामानि निबोध मे एतत् सर्वं जानीहि इति उक्तम्। अपि च योगः वर्तते वा पवित्रम् इति शब्दस्य? वर्तते, मया तदानीं प्रदर्शितं। पविः इत्यस्य अर्थः कः? कुलिशं विदुरं पविः इति अमरकोशे वर्तते। कुलिशं विदुरं पविः इति। पविः नाम वज्रायुधम् इत्यर्थः, वज्रम् इत्यर्थः। अनन्तरं वज्रे पविशब्दस्य रूढिर्वर्तते। पविशब्दवाच्यः कः? इन्द्रस्य वज्रायुधः, वज्रायुधं यद्वर्तते तत् अपि पविशब्देन तदपि वाच्यं भवति। तदेव उक्तं योगोऽपि पविः वज्रं कुलिशं विदुरं पविः इत्यभिधानात् तदपि त्रायते इति वा तस्मात् त्रायते इति वा अप्यक्षरसाम्यान् निर्ब्रूयात् इति न्यायेन पालकेन विष्णुना त्रायते इत्याद्यनेकार्थानुस्यूतेः। एवञ्च तत् सुदर्शनं विततं भुवनेषु व्याप्तम् इति लिखितम्। अस्य अर्थः कः? पविः नाम वज्रम् अर्थात् वज्रायुधं। तत् विष्णुः पालकेन विष्णुना
पविः वज्रायुधं त्रायते विष्णुना वज्रायुधं त्रायते रक्ष्यते इति पवित्रम्। एवञ्च सुदर्शनचक्रं किं करोति? इन्द्रहस्ते यद्वज्रायुधं वर्तते तादृशवज्रायुधस्य रक्षकं किं रक्षको भवति कः इति चेत् विष्णुहस्तगतसुदर्शनचक्रम्। एवञ्च विष्णुहस्तगतसुदर्शनचक्रेण रक्षितमस्ति किम् इन्द्रस्य वज्रायुधम्। अतः तस्य इन्द्रस्य वज्रायुधस्य तत् अत एव सुदर्शनचक्रस्य पवित्रम् इति नामधेयम् इति योगेनापि वक्तुं शक्यते। तस्मात् त्रायते इति वा एतत् पविं त्रायते तदेव अस्माभिरुच्यते। तस्मात् त्रायते इति नोच्यते अस्माभिः। पविं त्रायते अर्थात् वज्रायुधं रक्षति इति पवित्रम् इति व्युत्पत्त्या तथैव अर्थः स्वीकरणीयः। एवञ्च पवित्रशब्दस्य अर्थः कः? श्रीहरिहस्तगतसुदर्शनचक्रम् इत्यर्थः। यतः एवमपि वक्तुं शक्यते इति उक्तं। भगवद्गीतायां श्रीकृष्णः किम् उक्तवान् इति चेत् आयुधानाम् अहं वज्रम् इति उक्तवान्। एवञ्च परमात्मनः विशेषविभूतिरूपं कुत्र वर्तते? इन्द्रस्य वज्रायुधे वर्तते। एवञ्च इन्द्रस्य वज्रायुधं यद्वर्तते तस्मादपि श्रेष्ठमस्ति सुदर्शनचक्रम् इति अस्माकं ज्ञायते। अथवा पवेः त्रायते इति पवित्रम् इत्यपि विग्रहवाक्यं कर्तुं शक्यते। पवेः त्रायते इति पवित्रं वज्रायुधसकाशादपि परमात्मनः ये भक्ताः वर्तन्ते तान् भक्तान् त्रायते रक्षति। किं रक्षति? वज्रायुधम्। अतः पवित्रम् इति तस्य वज्रायुधप्रयोगः यदि अस्माकम् उपरि भवति तदानीं तस्मात् वज्रायुधात् यदा अस्माकं भीतिर्भवति तदा कं प्रति वयं रक्षणं भवेत् इति शरणं व्रजामः वयम् इति चेत् विष्णुं प्रति गच्छामः। यदि वज्रायुधात् अस्माकं भीतिर्भवति तदानीं वज्रायुधादपि अस्माकं रक्षणं करोति सुदर्शनचक्रम्। अतः पवित्रम् इति सुदर्शनचक्रस्य नामधेयम्। पवित्रम् इत्यस्य विग्रहवाक्यं कथं? पवेः त्रायते इति पवित्रम्। पवेः अर्थात् वज्रायुधात् अस्मान् विष्णुभक्तान् रक्षति कः? विष्णुहस्तगतचक्रं सुदर्शनचक्रम्। अतः तस्य नामधेयं पवित्रम् इत्यर्थः। अपि च एवञ्च सुदर्शनचक्रस्य पवित्रम् इत्यर्थः आयुधमध्ये अत्यन्तं एवञ्च वज्रायुधमपि निगृह्य इदं चक्रम् अस्मान् भक्तान् अस्मान् रक्षति इति दृष्ट्या पवित्रम् इति अत्र लिखितम्। अथवा एवं कर्तुं शक्यते विग्रहवाक्यं पवित्रम् इत्यस्य प इत्यस्य पाति इति पः पालकः इत्यर्थः। प वि पालकः कः? वि इत्यस्य अर्थः कः? विष्णुः इत्यर्थः। कथं वि इत्यस्य विष्णुः इत्यर्थः कथम्? एकाक्षरकोशे एवमुक्तं वि पक्षिपरमात्मनोः इति उक्तं। वि इत्यस्य पक्षी गरुडः इति एकः अर्थः वर्तते, विष्णुः इति अर्थः वर्तते। एवञ्च प वि
प इत्यस्य पाति इति पः पालकः पालकः कः वि वि इत्यस्य विष्णुः इत्यर्थः पालकः विष्णुः एवञ्च तद्वारा पविद्वारा त्रायते रक्षणं करोति इति व्युत्पत्त्या जगद्रक्षकः यः विष्णुः वर्तते तस्मिन् हस्ते यत् चक्रायुधं वर्तते तस्य पवित्रम् इति अन्वर्थं नामधेयम् इत्युच्यते। अतः भक्तानाम् उपद्रवकारिणः ये सन्ति राक्षसाः तान् सर्वान् निगृह्य भक्तान् रक्षति सुदर्शनचक्रम् इति दृष्ट्या पवित्रम् इति तत्र शब्दप्रयोगः भवति। अपि च प इत्यस्य पालकः वि इत्यस्य विष्णुः त्र इत्यस्य रक्षणम् इत्यर्थः इति एकैकस्यापि अक्षरस्य विशेषार्थान् वयं कथयितुं शक्नुमः। एतत् सर्वं कथं भवति इति चेत् अपि अक्षरसाम्यात् निर्ब्रूयात् इति निरुक्ते किञ्चित् वचनं वर्तते। एतदस्माभिः सर्वदा स्मर्तव्यम्, अतीव मुख्यं प्रधानं भवति एतत्। अपि अक्षरसाम्यात् निर्ब्रूयात् इति वर्तते निरुक्ते। अर्थात् एकस्य शब्दस्य यद् एकम् अक्षरं वर्तते शब्दे तादृश अक्षरस्य यदा अस्माभिः उच्चारणं भवति तदानीं तत्सामान्येन पूर्णशब्दमेव ग्रहीतुं शक्यते। तत्र पूर्णशब्दः ग्रहणीयः इति निरुक्ते उक्तम्। अपि अक्षरसाम्यात् निर्ब्रूयात् इति। एवञ्च लोके आद्यक्षराणां प्रयोगेन पूर्णशब्दः अस्माभिः गृह्यते इदानीं लोके। तदेव उक्तं तत्र अपि अक्षरसाम्यात् निर्ब्रूयात् इति। कदाचित् अस्माभिः इदानीम् उच्यते इदानीम् अस्माभिरपि इनिशियल् इति उच्यते इंग्लिश् मध्ये। तत्र मम एच् के सुरेश आचार्य इति वर्तते। के के इत्यस्य अर्थः कः? एकेन अक्षरेण के इत्यस्य कृष्णमूर्ति इति मम पितुः नामधेयम्। एवञ्च एकेनैव अक्षरेण पूर्णशब्दः अस्माकं ज्ञायते इति अपि अक्षरसाम्यात् निर्ब्रूयात् इति वर्तते। एवं रूपेण पवित्रशब्दः वर्तते। एवञ्च पवित्रशब्दस्य प पालकः वि विष्णुः त्र इत्यस्य रक्षणम् इत्यादि अर्थाः तस्मात् उत्पद्यन्ते। अपि च एवं रूपेण पवित्रशब्दस्य अर्थः कः इति एतावत्पर्यन्तम् उक्तम्। इदानीं मन्त्रस्य अर्थः उच्यते। ते पवित्रं हे विष्णो ते पवित्रं तव सुदर्शनचक्रं किं सुदर्शनचक्रं विततं सर्वत्र व्याप्तं भवान् व्याप्तः तद्वदेव तव हस्ते यत् सुदर्शनचक्रं वर्तते तदपि चक्रं सर्वत्र व्याप्तं वर्तते। अतः झटिति यः भक्तः विष्णुं प्रार्थयति तं भक्तं विष्णुः तत्समीपे एव चक्रं भवति तच्चक्रं रक्षति इति अयमर्थः। अतः सर्वत्र व्याप्तत्वं भगवतः विष्णोः केवलं न तद्हस्तगत सुदर्शनचक्रमपि सर्वत्र व्याप्तम् इति उक्तम् अत्र। तदेव उच्यते पवित्रं ते वितातं ब्रह्मणस्पते प्रभुर्गात्राणि पर्येति विश्वताः इति एतावद् अस्माभिः उक्तम्। अनन्तरम्
अतप्ततनूर्न तदामो अश्नुते श्रुताथ यद्वहं तत्तस्तमातत इति वर्तते।